मुकुलायमाननयनाम्बुजं विभोः मुरळीनिनादमकरन्धनिर्भरं मुकुरायमाणमृदुगण्डमण्डलं मुखपङ्कजं मनसि मे विजृम्भताम्। कमनीयकिशोरमुग्धमूर्तेः कळवेणुक्वणिताद्रुताननेन्धोः मम वाचि विजृम्भतां मुरारेः मधुरिं नः खणिकापि कापि कापि। मदशिखण्डिशिखण्डविभूषणं मदनमन्धरमुग्धमुखाम्बुजं व्रजवधूनयनाञ्चलवञ्चितं विजयतां मम वाङ्मयजीवितम्। पल्लवारुणपाणिपङ्कज सङ्गिवेणुरवाकुलं पुल्लपाटलपाटली परिवादिपादसरोरुहम् उल्लसन्मधुराद्युति मञ्जरी सरसाननं वल्लवीकुचकुम्भकुङ्कुमा पङ्किलं प्रभुमाश्रये। अपाङ्गरेखाभिः अभङ्गुराभिः अनङ्गलीलारसरञ्जिताभिः अनुक्षणं वल्लभसुन्दरीभिः अभ्यश्चमानं विपुमाश्रयामः। हृदये मम हृद्यविभ्रमाणां हृदयं हर्षविशाललोलनेत्रं तरुणं व्रजबालसुन्दरीणां तरलं किञ्चन धाम सन्निधत्ताम्। निखिलभुवनलक्ष्मी नित्यलीलास्पदाभ्यां कमलविपिनवीथि गर्वसर्वं कषाभ्याम्। प्रणमधभयदानप्रौढी गाढोद्धताभ्यां किमपि वहतु चेतः कृष्णपादाम्बुजाभ्याम्। प्रणयपरिणताभ्यां प्राभवालम्बनाभ्यां प्रतिपदललिताभ्यां प्रत्युहं नूतनाभ्यां। प्रतिमुहुरधिकाभ्यां प्रस्नुवल्लोचनाभ्यां प्रभवतु हृदये नः प्राणनाथः किशोरः।